हस्तायो दधिद्वे वृक्षपरिगुषः क्वानूनङ्गद्वो अर्थङ्गन्ता द्वो न पृथिव्याः क्वा भोगावो नरन्यन्ति क्वा वस्सुं नानव्यां सिमरोदः क्वा सुविता क्वा वो विश्वानि सौभागा यद्योऽयं वृष्णिमातरो मर्ता सस्यातना स्तोतावो अमृतः स्यात् मा वो मृगानयवासे चरित भूतजोष्यः पदायमस्यागादुप मोषणः परापद निरोधिर्दर्हणावदीत् परेष्टदृष्णाया सह सत्यं त्वेषामावन्तो धन्वन्तिद रुद्रिया सह मृहं गृण्वन्त्यभाताम् वाश्वेव विद्युन्मीमातिवत्सन्न मातासि शक्तिम् यदेषाम् वृष्टिरसज्जीम् दिवा चित्तमः कृण्वन्ति पर्जन्ये नोदबाहेन यत्र पृथिवीम् व्यन्दन्ति अधस्वनान् मरुतम् विश्वमासत्तपार्थिवम् अरेजन्तप्रमानुषाः मरुतो वेणुपाणिविश्चित्रारोदस्वधीरणो याते मखिद्रयामभिः स्थिरावस्सन्तु नेमयो तथा अश्वास एषाम् सुसंस्कृता अभिशावः अच्छावदातना गिराजरायै ब्रह्मानस्पतिम् अग्निम् मित्रम् न दर्शतम् मिमीः श्लोकमास्ये पर्जन्या इव ततनः गाया गायत्र मुख्यम् वन्दस्वमारुतम् गणन्त्वेषम् पाणस्योमर्किणम् अस्मे वृद्धा आसन्निः शतमानम् भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ओम्।